वार्तावली वीक्षकेभ्यः नमः। अद्य साक्षात्कारक्रमे तावत् विशिष्टः कश्चन युवा प्रत्युत्पन्नमतिः अष्टावधानी डॉक्टर उमा महेश्वरः अस्मत्समक्षम् उपस्थितः। तावत् उमा महेश्वर भवते तत्र नमः अथवा स्वागतं च अस्तु वार्तावल्याम्। आदौ अहं तत्र ज्ञातुकामः दर्शकान् च ज्ञापयितुकामः यत् अवधानं किं नाम अवधानस्वरूपं संस्कृतानुसारेण किम्? अवधानम्, अष्टावधानं, शतावधानम् एतादृशाः शब्दाः अत्यन्तं परिचिताः भवन्ति। अवधानम् इत्यत्र अव इत्युपसर्गपूर्वक डुधाय् धारणपोषणयोः इति धातोः तत्र ल्युटि अवधानमिति रूपं सिद्ध्यति इति शाब्दिकी व्युत्पत्तिः। अवधानम् इत्युक्ते चित्तस्य एकाग्रस्थितिः अवधानं। वामनः कथयति चित्तैकाग्र्यम् अवधानमिति। एकस्मिन् काले चित्तस्य एकाग्रस्थितिः तस्य स्थितेः सम्पादनम् अवधानमित्युच्यते। तादृश अवधानानि बहुविधानि भवितुमर्हन्ति। प्रज्ञावधानम् एवं स्मृतिकेन्द्रितम् अवधानम् एवमेव तस्य धारणावधानम् इत्यपि वदन्ति। अनन्तरं प्रतिभावधानम् इत्यपि उच्यते। प्रज्ञावधानम् इत्युक्ते गणितादिक्षेत्रेषु अत्यन्तं प्रत्युत्पन्नमत्या यदुत्तरं प्रतिपाद्यते तस्य आकलनं यद् उत्तरं प्रतिपाद्यते तस्य प्रज्ञावधानम् इत्युच्यते। अनन्तरं श्लोकादीनां ग्रन्थानां क्रमेण व्युत्क्रमेण अनुलोमक्रमेण विलोमक्रमेण यत्किमपि धारया कथ्यते तत्र धारणावधानम् अथवा स्मृतिकेन्द्रितम् अवधानमिति उच्यते। एवमेव प्रतिभावधानम् इत्युक्ते प्रच्छकेन निर्दिष्टं वस्तु किञ्च वृत्तं समुपाश्रित्य यत् पद्यं कथ्यते आशु तत्रैव अभिनवविन्यासाः प्रदर्श्यन्ते तस्य प्रतिभावधानमिति उच्यते। एवम् अवधानस्य त्रैविध्यम् अस्माभिः विलोक्यते। विशेषतः साहित्यावधानं केन्द्रीकृत्य साम्प्रतं किञ्चित् परिचयः प्रस्तूयते। एवम् अवधानस्य परिचयः। अष्टावधानी भवान्, तर्हि अष्टावधानित्वं कथं व्याख्याति? नाम भवान् वस्तुतः प्रसिद्धः शब्दः, तथापि भवान् यदि अस्मदीयदर्शकान् ज्ञापयेत् सरलया वाचा, तर्हि कथं तत्र उद्बोधयेत् यत् अष्टावधानम् इति? अष्ट इति शब्दः एव तत्र व्याख्याति। अष्टसङ्ख्याकप्रच्छकाः तत्र भवन्ति इति तदभिज्ञैः ज्ञायते। अष्टजनाः प्रच्छकाः भवन्ति, पुनः अवधानक्रिया प्रवर्त्यते इति स्वरूपं यस्यां कलायां भवति सा कला भवति अष्टावधानमिति कला। एवमेव 10 जनाः भवन्ति चेत् दशावधानं, 10 प्रच्छकाः, 10 अङ्गानि भवन्ति चेत् दशावधानमिति तस्य नाम। एवमेव तत्र द्विगुणिता अष्टावधानं, त्रिगुणिता अष्टावधानम् इत्येवं क्रमाः अपि सन्ति। एवं शतावधानम् इत्यपि शब्दः प्रसिद्धः। किञ्च शतावधानिनः अपि सन्ति। पूज्यः शतावधानी डॉक्टर आर् गणेशमहाभागाः, दुर्बलप्रभाकरशर्माणः एतादृशाः ज्येष्ठाः सन्ति। अत्र तत्र शतावधानम् इत्यत्र 100 अङ्गानि एव भवन्ति अथवा 100 प्रच्छकाः भवन्ति तदङ्गप्रवर्तकाः। अतः शतावधानम्। एवं सहस्रावधानम् इत्यपि शब्दः प्रसिद्ध्यति। किञ्च परम्परायां वर्तते। केचन सहस्रावधानिनः अपि सन्ति। अत्र अष्टावधानम् इत्यत्र 8 जनाः अष्टसु विषयेषु नानाविधप्रश्नान् तत्र कुर्वन्ति। तत्र द्वित्राणि अङ्गानि व्युत्पत्तिकेन्द्रितानि भवन्ति। कश्चन तत्र एवम् अङ्गानि भवन्ति। निषिद्धाक्षरी, समस्यापूरणं, दत्तपदी, सामान्यतः उद्दिष्टाक्षरी अथवा चित्रकाव्यम् एवम् अङ्गानि। एवम् अन्ते अत्र सङ्ख्याबन्धः, अप्रस्तुतप्रसङ्गः, आशुकाव्यं, काव्यवाचनम् एवम् अङ्गानि भवन्ति। श्लाघ्यम् एतत् अवधानं, नाम ईदृशम् अवधानं नूनं प्रशंसनीयमस्ति। परन्तु साधारणतः नाम यथा अवगम्यते यत् 8 विषयेषु नाम सकृत् युगपदेव अवधानं, नाम तदा अष्टावधानम् इति। युगपदेव अन्येषु विषयेषु यथा तत्र नाम तत्र क्षिपणं जातं, केनचित् किमपि उक्तं, केनचित् तत्र तर्जितम्, एवं सर्वं सकृदेव यदि स्यात्, युगपदेव स्यात्, नाम युगपदेव स्यात्, तर्हि तस्य अवधानं तदा भवितुमर्हति। तदपि अर्थः, सोऽपि अर्थः स्यात्। एवमेवम्। आम्, आर्य भवत्प्रश्नः अत्यन्तं स्पष्टः किञ्च सुन्दरश्च। अत्र अष्टावधानम् इत्यत्र एककालावच्छेदेन नाना अङ्गानि सः निर्वोढुं शक्नोति। तन्नाम एकस्मिन्नेव क्षणे सर्वमपि उत्तरं दातुं शक्यते इति नार्थः। इदं तत्र वैज्ञानिकतया अपि सत्यम्। एकक्षणावच्छेदेन वस्तुद्वयं
एकत्र स्थातुं नार्हति. 2 things cannot occupy same place at same time इत्येव उच्यते विज्ञानतत्त्वाधारेणापि. मम प्रश्नः एतत् सम्बद्धः एव पुनरपि यथा अक्ष्णोः विचलनमस्ति, मुखे स्मयः अस्ति, ललाटे स्वेदः अस्ति, सर्वं यदा एकत्र एव दृष्टिगतं भवति तदा धृत्य एकस्मिन्नेव समये कश्चित् वदेत् भवता सर्वम् एतत् दृष्टम्, अधुना एकैकशः एकवारं सर्वं न उत्तरयितुं शक्यते, परन्तु एकैकशः इदानीम् एतस्मिन् विषये भवान् करोतु. एवं न यत् तत्र दत्तपदी अस्ति, नाम क्रमः दत्तपदी इत्यस्य अस्ति, पुनरपि क्रमः अग्रिमस्य क्रमस्य खण्डस्य वा अस्ति, एवं न. यदि एवं स्यात् तर्हि मन्ये अष्टावधानिस्वरूपं यदस्ति तद् इतोपि नाम प्रसिद्धं स्यात्. अन्ये ये आधुनिकाः ये जनाः ये संस्कृते तथा न स्निह्यन्ति तेपि अधिकमुग्धाः भवेयुः, न एवम्? आहत्य इदं सत्यं, परन्तु तद् घण्टात्रयात्मके काले तत्र पूर्णतः तानि अङ्गानि समाश्रित्य प्रवृत्तान् प्रश्नान् सर्वान् सः समाधातुं शक्नोति. किञ्च अग्रिम आवर्तप्रवेशकाले धारया पूर्वमुक्तं सः स्मृत्वा कथयति. भावप्रतिस्पन्दः एकविधः, बुद्धिप्रतिस्पन्दः अपरविधः इत्येवं भवितुमर्हति. अतः अत्र अवधानमिति मनसः किञ्च बुद्धेः अत्यन्तं स्थैर्यमिति वक्तुं शक्यं. वस्तुतः अष्टावधानी भवान्, ततः पूर्वं शोधोपाधिः अपि अर्जितः. तत्र कः शोधविषयः? मम शोधविषयस्तावत् संस्कृतरूपकस्थानां वाचोयुक्तीनां व्याकरणदृष्ट्या विमर्शः इति शोधविषयः. वाचोयुक्तिः मम अध्ययनविषयः तत्र. एवं तर्हि वाचोयुक्तिविषये सोदाहरणं निरूपयतु. उत्तमम्. इदानीं कूपमण्डूकः अथवा गेहेशूरः अथवा चषकचुम्बनमात्रपरः अथवा कोमे द्वितीयां जिह्वां यच्छति अथवा रामबाणः, सुग्रीवाज्ञा, भगीरथप्रयत्नः, एवं भीष्मप्रतिज्ञा, बहुविधाः शब्दाः सन्ति. इमे शब्दाः नितान्तं संस्कृत्या समुत्पन्नाः, भाषया, सामाजिकस्थित्या वा व्यवहारपथम् आश्रिताः. उदाहरणार्थं कूपमण्डूकः इति शब्दः स्वीक्रियताम्. तत्र कूपमण्डूकः इत्युक्ते लोकज्ञानशून्यः इत्यर्थः. तस्य केवलम् एकत्रैव किञ्चिदिव गतिरस्ति, लोकज्ञानं तस्य नास्ति इति तात्पर्यं. कूपे विद्यमानस्य मण्डूकस्य प्रकाशदर्शनं सर्वं कदा वा जायते, न वा? तर्हि लोकज्ञानशून्यः इत्येव शब्दः वक्तुं शक्यः, परन्तु कूपमण्डूकः इति शब्दः किमर्थं प्रयुज्यते? एवं लाक्षणिकः शब्दः, लाक्षणिकः व्यवहारः भवति. लोकाः एवमेव प्रवर्तन्ते, अतः एवं प्रयोक्तुमिच्छन्ति. अग्निर्माणवकः, सिंहो माणवकः, एवं तत्र रीतिरपि शास्त्रेषु दृश्यते. वाचि निपुणः यः स एव वाचोयुक्तिपटुर्वाग्मी इत्येव अमरकोशः. वाचि निपुणः, वाग्दर्शितपथे निपुणः इति शब्दकल्पद्रुमः व्याख्याति. एवमेव वाचः एव कश्चन प्रकारः भवति. लोके जनस्य यथा जीवनं भवति तद्वत् भाषायाः अपि किमपि जीवनं भवति. तज्जीवनकाले वागेव कञ्चन पन्थानम् अन्विष्यति. सः पन्थाः एव वाचः पन्थाः. तत्र यः विशिष्टाः स्वारस्यांशाः वाचा मृग्यन्ते, तत्र पदानि निष्पद्यन्ते, तादृशपदानि एव वाचोयुक्तयः. सत्यं. तर्हि वाचः प्रसङ्गः साम्प्रतं भाषायाः प्रसङ्गः, अत एव सम्बद्धः प्रश्नः यत् भाषायाः स्वरूपं नाम संस्कृतस्य विशेषतः नाम साम्प्रतं द्विधा मन्यमानमस्ति. नाम सरलं संस्कृतं, नाम सुन्दरं संस्कृतं, नाम प्रौढसंस्कृतं वा प्रौढतरं वा ततः अन्यदपि भवितुम् अर्हति, परन्तु साधारणतः द्विधा. तर्हि वाचोयुक्त्यर्थं नाम भाषायाः सौन्दर्यार्थं किं किं तत्र स्वीकर्तुं शक्येत? यतः आधुनिकाः ये सन्ति ते नाम सरलं तु व्यवहर्तुं सिद्धाः, परन्तु सुन्दरं प्रयोक्तुम् इच्छन्ति, परन्तु न झटिति ते विज्ञाः भवन्ति. शिबिरादीनां मुखेन यः शिक्षणक्रमः प्रवर्तते तत्र वा कश्चन स्तरः अस्माभिः प्राप्यते, परन्तु तदुत्तरवर्तिस्तरेषु अवश्यं परिश्रमः करणीयः. वस्तुतः साहित्यभूषिता वाणी अपि अत्र सुन्दरी यथा भवति, तद्वदेव सिद्धाशैली, भाषायाः सिद्धव्यवहारक्रमः कश्चन यदि ज्ञातव्यः, अवश्यं श्रीमद्वाल्मीकिरामायणं, पञ्चतन्त्रग्रन्थः अथवा हितोपदेशग्रन्थः, कथासाहित्यं वा अथवा अर्थशास्त्रादिग्रन्थाः, अभिजातवाङ्मयम् अवश्यम् अस्माभिः उपासनीयं. तत्रैव नाम अध्येतव्यं, बहुधा परिशीलनीयं, प्रयोगाः आकलनीयाः.
तदैव भाषायाः कश्चन स्वारस्यविशेषः भाषायाः धर्मविशेषः विज्ञायते तदा अस्माभिः सुन्दरी काचन भाषा प्रयोक्तुं शक्यते इति अत्र अभिप्रायः। बहुशः धन्यवादाः। मन्ये साम्प्रतम् अस्मदीयाः येऽपि दर्शकाः ते अष्टावधानविषये ज्ञातवन्तः, विशिष्य अथ वाचोयुक्तीनां प्रयोगवैलक्षण्यविषये ज्ञातवन्तः, भाषायाः नाम भूषणं नाम किं भवितुमर्हति, भाषायां गाम्भीर्यं भाषायाः सौन्दर्यं कथमाप्तुं शक्यते, एतत् सर्वं नाम अस्मदीयाः दर्शकाः ज्ञातवन्तः, संस्कृतानुरागिणः ज्ञातवन्तः। तदर्थम् अहं दर्शकपक्षतः अथ वार्तावलिगणपक्षतः अपि विशिष्य भवते धन्यवादान् समर्पयामि। नमो नमः। धन्योऽस्मि। जियात् गीर्वाण भारती।